ॐ या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धि रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धि रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शांति रूपेण संस्थिता तृष्णा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दया रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः ॐ विद्या समस्तास्तव देवि भेदास्त्रिय समस्ता सकला जगत्सु त्वयैकया पूरितमं वैतत् काते स्तुतिस्तव्यपरापरोक्ति त्वं वैष्णवी देविरनन्तवीर्या विश्वस्य बीजं परमासी माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रपन्ना भुवि ॐ ऐं ह्रीं श्रीं श्रीशैलपुत्रीदेव्यै नमः ॐ ऐं ह्रीं श्रीं श्री शैलपुत्री शैलपुत्रीदेव्यै नमः ॐ ऐं ह्रीं श्रीं श्री ब्रह्मचारिणी ब्रह्मचारिणीदेव्यै नमः ॐ ऐं ह्रीं श्रीं श्रीब्रह्मचारिणीदेव्यै नमः ॐ ऐं ह्रीं श्रीं श्रीचन्द्रघण्टादेव्यै नमः ॐ ऐं ह्रीं श्रीं श्रीचन्द्रघण्टादेव्यै नमः ॐ ऐं ह्रीं श्रीं श्रीकूष्माण्डादेव्यै नमः ॐ ऐं ह्रीं श्रीं श्रीकूष्माण्डा देवये नमः ॐ ऐं ह्रीं श्रीं श्री दुर्गा देवये नमः ॐ ऐं ह्रीं श्रीं श्री दुर्गा देवये नमः ॐ ऐं ह्रीं श्रीं श्री दुर्गा देवये नमः ॐ ऐं ह्रीं श्री सिद्धारूढाय नमः ॐ श्री सिद्धारूढसद्गुरवे नमः ॐ श्रीगुरुनाथढाय नमः ॐ श्री गुरुनाथारूढाय नमः ॐ श्रीगुरुभ्यो नमः ॐ ऐं ह्रीं श्रीं श्रीं दुर्गादेव्यै नमः ॐ ऐं ह्रीं श्रीं श्रीं दुर्गादेव्यै नमः ॐ ऐं ह्रीं श्रीं श्रीं शिवयोगेश्वराय नमः ॐ ऐं ह्रीं श्रीं शिवयोगीश्वराय नमः ॐ नमः शिवाय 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 ॐ नमः ॐ श्रीरेवय्य शिवयोगिने नमः ॐ श्री श्रीशिवयोगीश्वराय नमः ॐ श्रीगुरवे नमः ॐ श्री दुर्गा दुर्गादेव्यै नमः ॐ श्री श्रीसिद्धराम शिवयोगिने नमः ॐ श्री श्रीसिद्धराम शिवयोगीश्वराय नमः ॐ श्री श्रीगुरवे नमः ॐ श्री श्रीगुरवे नमः ॐ श्रीगुरवे नमः ॐ श्रीगुरवे नमः ॐ श्री दुर्गादेव्यै नमः ॐ श्री दुर्गादेव्यै नमः ॐ श्री अम्बा परमेश्वरी देव्यै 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 नमः ॐ श्री कात्यायनी देव्यै नमः ॐ श्री श्रीकात्यायनी देव्यै नमः ॐ श्री दुर्गा दुर्गादेव्यै नमः ॐ श्री कालरात्रि श्रीकालरात्रिदेव्यै नमः ॐ श्री कालरात्रि श्रीकालरात्रिदेव्यै नमः ॐ श्री कालरात्रि श्रीकालरात्रिदेव्यै नमः श्री महागौरी देव्यै नमः ॐ श्री महागौरी देव्यै नमः ॐ श्री महागौरी देव्यै नमः ॐ श्री महागौरी देव्यै नमः श्री पार्वती देव्यै नमः ॐ श्री पार्वती देव्यै नमः ॐ श्री सिद्धिदात्रीदेव्यै नमः ॐ श्री सिद्धिदात्रीदेव्यै नमः ॐ श्री दुर्गादेव्यै नमः ॐ श्रीराजराजेश्वरि देव्यै नमः ॐ श्री दुर्गादेव्यै नमः ॐ श्रीराजराजेश्वरि देव्यै नमः ॐ श्री अन्नपूर्णायै नमः ॐ श्री आदिपराशक्त्यै नमः ॐ श्रपराशक्त्यै नमः ॐ श्री दुर्गादेव्यै नमः ॐ श्री अम्बापरमेश्वरि देव्यै नमः ॐ श्रीराजराजेश्वरि देव्यै नमः ॐ श्री अम्बापरमेश्वरि देवये नमः ॐ श्री राज राजेश्वरी देवये नमः